एतानि पादहर्यात्मनि स्नानि पुनरात्मन समर्पयामि। ओम भूर्भुवस्सः ओम भूर्भुवस्सः सीतारामाभ्यां नमः। आत्मयं जलं प्रतिग्रह्यताः गन्धक्षतः। ॐ हरिः ॐ श्रीगण्डां चन्दनं देव्यं गण्डान्यां सुमनोहरं विलेपनं सुश्रेष्ठो चन्दनं प्रतिगृह्यताम्। अक्षता सुश्रेष्ठो कुङ्कुमास्ता सुशोभिता मया निवेदिता भक्त्या गृहाण परमेश्वर। श्रीगण्डं चन्दनं दिव्यं गण्डाढ्यं सुमनोहरं विलेपनं सुश्रेष्ठो चन्दनं प्रतिगृह्यतामः। माल्यादि सुगन्धीनि मालत्यादीनि वैष्णवतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। ॐ भूर्भुवस्सः नमः। पुष्पं प्रतिगृह्यतामः। धूपं रसोद्धूतो गण्डाटकदत्तमः। आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतामः। ॐ भूर्भुवस्सः नमः। धूपं आघ्रापयामि नैवेद्यम्। ॐ नाभ्यायासीदन्तरिक्षगुं शीर्ष्णो जोः।